श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्रम्। श्रीणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गं
जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्युतिं पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने
जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगीजनप्रियम् भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीम् सौन्दर्यस्य महीं नवाब्दवयसम् गौरीं कुलालापिनीम् मालापुष्पसृणीगुणाञ्चितकराम् पूगप्रमाणस्तनीम् बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्राम् नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा
मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगी जनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम्
अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिं पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसम् गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा
मन्नप्रदाननिरतां स्तनभारनम्राम् नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पसृणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान्
अधिरुह्य जपारुणं तुरंगं करपद्माञ्चितवेत्रपाशशक्तिः परिभूत विपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिं पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनं कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगीजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं मालापुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम्
वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणम् तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसम् बालारुणसमुद्दितिम् पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गम् जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गम् प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगी जनप्रियम् भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रेणिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत्पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनीम् सौन्दर्यस्य महीं नवाब्दवयसम् गौरीं कुलालापिनीम् मालापुष्पसृणीगुणाञ्चितकराम् पूगप्रमाणस्तनीम्
बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिं पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गम् प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगी जनप्रियम् भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात् श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैकलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणदुतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः
अञ्चत्पञ्चशिखोच्चमञ्च निकटे चक्रासनाध्यासिनीम् सौन्दर्यस्य महीं नवाब्दवयसम् गौरीं कुलालापिनीम् माला पुष्पसृणी गुणाञ्चितकराम् पूगप्रमाणस्तनीम् बालां श्रीललिताम्बिका दुहितरम् लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशाक्तिचक्रा रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वम् सुखमारूढवती सुवर्णवर्णा तिलसन्मणिमित्रपाशहस्ता परिभूयात् परमेश्वरी स्वपत्नान् अधिरुह्य जपारुणं तुरङ्गम् करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् ऋणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नित्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उद्यञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशिम् नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिम् श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्द्रचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोतंसं बालारुणसमुद्दितिम् पाशाङ्कुशवराभीतिकरम् शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीविनम् कुचे कलितवल्लकं गुरुकृपारसं लोचने जपासहृदयं रुचो जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देव अवधूतं दिगम्बरम् भस्मोद्दुलित सर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वा गुरुं योगी जनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनम् समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।